लक्ष्मीं च तत्र संस्थां च नमामि शुभदां शिवां। नमस्ते पद्मनाभाय नमस्ते गरुडध्वज नमस्ते मधुसूदन नमस्ते पुरुषोत्तम। नमस्ते विश्वरूपाय विश्वभर्त्रे नमोऽस्तु ते। नमस्ते देवदेवेश लोकनाथ नमोऽस्तु ते। नमस्ते देवदेवेश लोकनाथ नमोऽस्तु ते। लक्ष्मीं च पद्ममालां च पद्मनाभप्रियां शुभां पद्मासना पद्मकरां नमामि सुरपूजितां। त्वं माता सर्वलोकानां विष्णुस्त्वं परमं बलं त्वं दाता सर्वभूतानां त्वं गन्ता परमं पदं। त्वं श्री त्वं ह्री त्वं कीर्तिश्च त्वं लक्ष्मीर्विष्णुवल्लभे। त्वं प्रीति त्वं समृद्धिश्च त्वं सन्ध्या त्वं सरस्वती। त्वं दया त्वं कृपा लक्ष्मी त्वं भूषैव शोभना त्वं भक्तानां वरं दात्री त्वं मोक्षप्रदायिनी। नमस्ते कमलकान्त नमस्ते कमलालये नमस्ते करुणारूपे नमस्ते जगतां पते। अनाथनाथ दीनार्थ निवारिण्यै नमोऽस्तु ते। जनार्दन नमस्तेऽस्तु सर्वदुःख निवारक। भक्तानां रक्षणार्थाय यः सदा संस्थितो हरि लक्ष्म्या सह सदा वन्द्य सर्वकामार्थसिद्धिदः। यस्य ध्यानं सदा कुर्यात् लक्ष्मीनारायणं प्रभुं तस्य कुटुम्बे न दारिद्र्यं न च दुःखं न तु व्यथा। स्मृतिमात्रेण विप्राणां पुण्यं कोटिगुणं भवेत्। नमस्ते लक्ष्मीनारायण दिव्य दामोदरोत्तम। लक्ष्मीनारायणो देवो भक्तानां वरदः सदा यः पठेत् प्रातः काले तु सर्वपापैः प्रमुच्यते। नित्यं यः पाठयेत् नित्यमिदं स्तोत्रं समाहितः तस्य कुले न दारिद्र्यं न च रोगभयं भवेत्। श्री लक्ष्मीनारायण।